नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। प्रधानमंत्री तथा भाजपेति दलस्य वरिष्ठः नेता नरेंद्र मोदी अवदत् यत् निर्धनानां मध्यमवर्गस्य च कल्याणमेव दलस्य सर्वोच्च प्राथमिकता अस्ति। असम राज्यस्य गोगामुख नगरे निर्वाचन समारोहं सम्बोधयन् प्रधानमंत्री अवदत् यत् सर्वसमावेशक विकासाय भाजपेति दलम् अवसंरचना क्षेत्रे शिक्षायां स्वास्थ्य सेवायां च निरन्तरम् अवधानं प्रदत्तवान्। श्री मोदी अवदत् यत् असम राज्ये एनडीए शासनस्य गत 10 वर्षेषु राज्ये महती प्रगतिः अभवत्। सः अग्रे अवदत् यत् डबल इंजिन सर्वकारः राज्ये चिरस्थायी शान्तिम् आनेतुं साहाय्यं कृतवान्। बहवः युवकाः हिंसातः अधिक सुरक्षितं भविष्यं प्रति गच्छन्तः सन्ति। नवदेहल्यां पश्चिम एशिया संघर्षस्य प्रभावानां समीक्षां कुर्वन् भारत सर्वकारेण सुदृढाश्वासनं दत्तम्। कृषि मंत्रालयस्य अवर सचिवा डॉक्टर मनिंदर कौर द्विवेदी ह्यः उक्तवती यत् देशे सर्वेषां सस्यानां बीजानि पर्याप्तरूपेण उपलब्धानि सन्ति। तया सूचितं यत् 85,100 लक्ष क्विंटल परिमितानि खरीफ शस्यबीजानि तथा च खरीफ ऋतौ आवश्यकस्य उर्वरकस्य भागः ओपनिंग स्टॉक इति रूपेण सञ्चितः अस्ति। लोकसभायां प्रश्नकालसमये पूरक प्रश्नानाम् उत्तरं यच्छन् रेल मन्त्री अश्विनी वैष्णवः न्यगादीत् यत् रेल विभागस्य अस्मिन् वर्षे अंकीय आयम् आवण्टितम्। अनेन देशस्य प्रत्येकः नागरिकः विशेषतः निर्धनाः मध्यमवर्गीय जनाः च लाभान्विताः भविष्यन्ति। मन्त्रिणा स्पष्टीकृतं यत् विगत दशके रेल क्षेत्रे कृतेन बृहत् निवेशेन देशस्य रेल जालस्य आधुनिकीकरणं जातम्, यस्य प्रत्यक्ष लाभः सामान्य जनानां यात्रा सुविधासु दृश्यते। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अवदत् यत् संविधान सदनस्य 58 भित्तिचित्राणि केवलं कलाकृतयः न सन्ति, तानि भारतस्य सभ्यता यात्रां प्रदर्शयन्ति। श्री राधाकृष्णन् वर्यः नवदेहली नगरे राज्यसभायाः सदस्या सुधा मूर्तिना लिखितस्य पुस्तकस्य टाइड्स ऑफ टाइम इत्यस्य विमोचनं कुर्वन् एतत् उक्तवान्। अद्यतन नूतन वित्तीय वर्षात् देशे अनेके महत्वपूर्णाः आर्थिक परिष्काराः प्रवृत्ताः। 6 दशकेभ्यः पुरातनस्य आयकर अधिनियमस्य स्थाने अद्यतनः 25-20सहस्रतमवर्षस्य नूतन आयकर अधिनियमः प्रवृत्तो जातः। अस्य मुख्य उद्देश्यं कर प्रणाल्याः सरलीकरणं, पुरातन नियमानां निष्कासनं तथा च करदातॄणां कृते अनुपालनं सुगमं करणम् अस्ति। भारतीय रिजर्व बैंक इत्यस्य निर्देशनानुसारं ह्यः सर्वेभ्यः डिजिटल व्यवहारेभ्यः द्विस्तरीय प्रमाणीकरणम् अनिवार्यं भविष्यति। अपि च फास्टैग वार्षिक शुल्कस्य नूतनाः नियमाः तथा च पैन कार्ड निर्माणस्य अद्यतनीकरणस्य च परिष्कृताः नियमाः अपि ह्यः कार्यान्वितम् अभवत्। पश्चिम एशिया संघर्षस्य प्रभावेन तैल विपणिभिः वाणिज्य एलपीजी मूल्ये 15,100 रूप्यकाणां वृद्धिः कृता। इंडियन ऑयल मंत्रालयस्य सूचनानुसारं नवदेहल्यां 11 किलोग्राम परिमितस्य वाणिज्य कोषस्य मूल्यम् अधुना 8,200 रूप्यकाणि अभवत्। राज्यसभया केन्द्रीय सशस्त्र आरक्षक बल विधेयकं ध्वनिमतेन पारितं। गृह राज्य मंत्री नित्यानंद रायः गत सप्ताहे एतद् विधेयकं प्रस्तुतवान्, यस्य मुख्य उद्देश्यं ग्रुप ए सामान्य कर्तव्याधिकारिणां नियुक्ति, सेवा, अनुशासनं च नियमनं करणीयम् इति। अस्मिन् वर्षे मार्च मासे वस्तु सेवा करस्य आहत्य संग्रहः गत वर्षस्य तुलनया 8.8% वर्धित्वा 2 लक्ष कोटि रूप्यकाणां स्तरम् अधिगतम्।
मानवाधिकारः समूहः BWF इति बलूच महिला मञ्चः अन्ताराष्ट्रिय समुदायं प्रति पाकिस्तान देशं बलूचिस्ताने निरन्तरं बलात् अन्तर्धानं तथा च न्यायेतर हत्यायाः कृते उत्तरदायिनं कर्तुं साग्रहं प्रार्थितवान्। भारत ऋतुविभागेन IMD इत्यनेन छत्तीसगढ़ महाराष्ट्र तेलंगाना प्रदेशेषु ओलावृष्ट्या सह मेघवृष्टेः पूर्वानुमानं कृतम् अस्ति। मेघालय असम राज्ययोः अरुणाचल प्रदेशे प्रचण्ड वृष्टेः विभागेन पूर्वानुमानं प्रकटितम् अस्ति। ऋतुविभागेन असम मेघालय ओडिशा तेलंगाना इत्येतेषु राज्येषु दिने मेघगर्जनस्य विद्युद्योतनस्य च पूर्वानुमानं कृतम्। शुक्रवासरं यावत् वायव्य भारते अधिकतमं तापमानं क्रमेण 2-4 डिग्री सेल्सियस् यावत् वर्धयिष्यति इति विभागेन उक्तम्। इति वार्ताः। धन्यवादाः।